be chanting Ashvino Shukta, followed by Ashtanga Hridayam Sutrastan chapter 1, and ending with a few verses from Rig Veda. I'll be chanting from memory, so I've kept my eyes closed. Ragadirugan Satatanusaktan Asheshakaya Prashitan Sheshan Otsukya Moharatidan Jagana यो पूर्ववैद्याय नमोऽस्तु तस्मै साक्षात् मूलप्रमाणाय विष्णवे एमिततेजसे आद्याय सर्ववेदानां ऋग्वेदाय नमो नमः श्रीगुरुभ्यो नमः हरि ओम् हरि ओम् ग्रावाणेव तदितर्थं जरेथे गृध्रे एव वृक्षं निधिमन्तमच्च ब्रह्माणे एव विदथ उक्तशासा दूतेव हव्याजन्या आपुरुत्रा प्रातर्या वा आणारथ्ये एव वीराजेव यमावरमास चेथे मेने इव तन्वा शुम्भमाने दम्पतीव क्रतुविदाजने एषु शृङ्गे एव नः प्रथमागन्तमर्वाक् छपाविभजर्भुराणातरोभिः चक्रवाकेव प्रतिवस्तो ओरुस्रार्वाञ्चा आयातं रथ्ये एव शक्रा नावेव नः पारयतं युगेव नभ्ये एव नः उपधीव प्रधीव श्वाने एव नो अरिषण्या तनूनां कृगलेव विस्रसः पातमस्मान् वाते एव जुर्या नद्ये एव रीतिरक्षीव चक्षुषाया आतमर्वाक् हस्ता आविव तन्वे शम्भविष्ठा पादे एव नो नयतं वस्यो अच्छ ओष्ठा आविव मध्वास्ने वदन्तास्तना आविव पिप्यतं जीवसे एनः नासे एव नस्तन्वो रक्षितारा कर्णा आविव शुश्रुता आभूतमस्मे हस्ते एव शक्तिमभिसन्ददीनः श्यामे एव न समजतं रजा आंसि इमा गिरो अश्विना युष्मयन्तीः श्नोत्रे एणेव स्वधितिं संशिशीतम् एतानि वामश्विना वर्धनानि ब्रह्मस्तोमं मृत्समदासो अक्रन् तानि न राजुजुषाणोपयातं बृहद्वदेम विदथे सुवीरा आह हरि ओम् हरि ओम् एष वा आं देवावश्विना कुमार सा आह देव्यः दीर्घायुरस्तु सोमकः तं युवं देवावश्विना कुमारं सा आह देव्यं दीर्घायुषं कृणोतन हरि ओम् अथात आयुष्कामी अध्यायं व्याख्यास्यामः इति हस्माहुरात्रेयादयो महर्षयः आयुः कामयमानेन धर्मार्थसुखसाधनम् आयुर्वेदोपदेशेषु विधेयः परमादरः ब्रह्मा स्मृत्वायुषो वेदं प्रजापतिमजिग्रहत स्वश्विनौ तौ सहस्राक्षं सोत्रिपुत्रादिकान् मुनीन् ते अग्निवेशादिकांस्ते तु पृथक् तन्त्राणि ते निरे तेभ्योऽति विप्रकीर्णेभ्यः प्रायसारतरोच्चयः क्रियतेष्टाङ्गहृदयं नातिसंक्षेपविस्तरम् कायबालगृहोर्ध्वाङ्गशल्यदंष्ट्राजरावृषान् अष्टावङ्गानि तस्याहुः चिकित्सायेषु संश्रिता वायुपित्तं कफश्चेति त्रयोदोषा समासतः विकृता विकृता देहं घ्नन्ति ते वर्तयन्ति च ते व्यापिनोऽपि हृन्नाभ्यो अधोमध्योर्ध्वसंशयाः
वयोः रात्रिभुक्तानां तेऽन्ते मध्यदिकाक्रमात् तैर्भवेत् विषमस्तीक्ष्णो मन्दश्चाग्निसमैः समः कोष्ठक्रूरो मृदुर्मध्यो मध्यस्यात्तैः समैरपि शुक्रार्तवस्थे जन्मादौ विषेणेव विषक्रिमेः तैश्च तिस्रप्रकृतयो हीनमध्योत्तमा पृथक् समधातु समस्तासु श्रेष्ठा निन्द्या द्विदोषजाः तत्र रुक्षो लघुशीतखरसूक्ष्मश्चलोनिलः पित्तं सस्नेहतीक्ष्णोष्णं लघुविस्रं सरं द्रवम् स्निग्धशीतो गुरुर्मन्द श्लक्ष्णसान्द्रमृदुस्थिराः स्निग्धशीतगुरुर्मन्द श्लक्ष्णमृत्स्नस्थिरकफाः संसर्गसन्निपातश्च तद्विक्रिक्षयकोपतः रसाशृङ्मांसमेदस्ति मज्जशुक्राणि धातवः सप्तदुःश्यामलामूत्रशकृत्स्वेदादयोऽपि च वृद्धिसमानैः सर्वेषां विपरीतैः विपर्ययः रसास्वादम्ललवणतिक्तकोषणकषायकाः षड्द्रव्यमाश्रितास्ते च यथा पूर्वं बलावहाः तत्राद्यमारुतं घ्नन्ति त्रयस्तिक्तादयः कफम् कषायपित्तमधुराः पित्तमन्ये तु कुर्वते शमनं कोपनं स्वस्थहितं द्रव्यमिति त्रिधा उष्णशीते गुणोत्कर्षात् तत्र वीर्यं द्विधा स्मितम् त्रिधा विपाको द्रव्यस्य स्वादम्लकटुकात्मकाः गुरुर्मन्दहिमस्निग्धश्लक्ष्णसान्द्रमृदुस्थिराः गुणाशसूक्ष्मविशदा विंशतिः स विपर्ययाः कालर्थकर्मणां योगो हीनमध्यतिमात्रकाः सम्यग् योगश्च विज्ञेयो रोगारोगैककारणम् रोगस्तु दोषवैषम्यं दोषशाम्यमरोगताः निजागन्तु विभागेन तत्र रोगाद्विधा स्मृतम् तेषा कायमनोभेदात् अधिष्ठानमपि द्विधा रजस्तमश्च मनसौ द्वौ च दोषा उदाहृतौ दर्शनस्पर्शनप्रश्ने परीक्षेत च रोगिणां रोगनिदानप्राग्रूपलक्षणोपशयाप्तिभिः भूमिदेहप्रभेदेन देशमाहुरिह द्विधा जाङ्गलं वातभूयिष्ठमनुपं तु कपोल्बणं साधारणं सममलं त्रिधा भूदेशमादिशेत् क्षणादिर्व्याध्यवस्था च कालो भेषजयोगकृत शोधनं शमनं चेति समासादौषधं द्विधा शरीरजाणां दोषाणां क्रमेण परमौषधम् वस्तिर्विरेको वमनं तथा तैलं घृतं मधु धीधैर्यात्मादिविज्ञानां मनोदोषौषधं परम् विषग्द्रव्यानुपस्थाता रोगीपादचतुष्टयं चिकित्सितस्य निर्दिष्टं प्रत्येकं तच्चतुर्गुणं दक्षस्तीर्थार्थशास्त्रार्थो दिष्टकर्मा शुचिर्भिषक बहुकल्पं बहुगुणं सम्पन्नं योग्यमौषधम् अनुरक्तशुचिर्दक्षो बुद्धिमान् परिचारकः आढ्यरोगी विषग्वश्यो ज्ञापकसत्त्ववानपि साध्युसाध्य इति व्याधि द्विधादौ तु पुनर्द्विधा सुसाध्यकृच्छ्रसाध्यश्च याप्ययश्चानुपक्रमाः सर्वौषधशमे देहे यूनो पुंसोचितात्मनः अमर्मगल्पहेत्वग्ररूपरूपानुपद्रवाः अतुल्यदुष्यदेशर्तु प्रकृतिपादसम्पदि ग्रहेषु अनुगुणेशेकदोषमार्गनवसुखाः शास्त्रादिसाधनं कृच्छ्र शङ्करे च ततो गदाः शेषत्वादायुषो याप्य पथ्याभ्यासाद्विपर्यये औत्सुक्यमोहरति कृददिष्टरिष्टक्षनाशनः त्यजेतार्तं भिषग्भूपे दुष्टं तेषां द्विषं हीनोपक्रमणो व्यग्रमविधेयं गतायुषं चण्डं शोकातुरं भीरुं कृतघ्नं वैद्यमानिनं तन्त्रशास्त्रपरं चातो वक्षते अध्यायसङ्ग्रहाः आयुष्काम्यदिनत्विह रोगानुत्पादनद्रवाः अन्नज्ञानरसंरक्षा मात्रद्रव्यरसाश्रयाः
दोषादिज्ञान तद्भेदात् तच्चिकित्सादुपक्रमाः शुद्ध्यादिस्नेहन स्वेद रेखास्थापननावनम् धूमगण्डूषदृक्षेक तृप्तियन्त्रकशस्त्रकम् शिराविधिशल्यविधिः शस्त्रशाराग्निकर्मिकौ सूत्रस्थानमिमिध्याय त्रिंशत्शारीरमुच्यते गर्भवक्रान्ति तद्व्यापतदङ्गमर्मविभागिकं विकृतिदूतजं षष्ठं निदानं सार्वरोगिकम् ज्वराशिक्श्वास यक्ष्मादि मदाद्वर्षोऽतिसारिणां मूत्रघातप्रमेहानां विद्युदादौ उदरस्य च पाण्डुकुष्ठनिलतानां वातस्रस्य च षोडश चिकित्सिते ज्वरे रक्ते काशिश्वासे च यक्ष्मणि वमो मध्याद् अर्शसु विषिद्वौदौ च मूत्रिते ग्रन्थ्यादौ शूद्ररोगेश विधृदौ गुल्मजठर पाण्डुशोफविसर्पिषु कुष्ठश्वित्रानिलव्याधि वातश्रेषु च चिकित्सितं चत्वारिंशो इति व्याधि कल्पसिद्धिरतः परं कल्पो वमे विरेकस्य तत्सिद्धिर्वस्ति कल्पनाः सिद्धिवस्त्यापदां षष्ठो द्रवकल्पत उत्तरम् बालोपचारे तद्व्याधौ तद्ग्रहेदौ च भूतगे उन्मादयथ स्मृतिभ्रंशे द्वौ वर्त्मसु सन्धिषु दृष्टमौलिङ्गनाशेषु त्रयोदौ च सर्वगे कर्णनासामुखशिरोर्रणेभङ्गे भगन्धरे ग्रन्थ्यादौ शूद्ररोगेषु गुह्यरोगे पृथग्द्वयम् विषेभुजङ्गे कीटेषु मूषकेषु रसायने चत्वारिंशन्नपत्यानाम् अध्यायो बीजपोषणः इति अध्यायशतं विंशं षड्भिस्तानैरुदीरितम् इति श्रीवैद्यपतिसिंहगुप्तसूनु वाग्भटविरचितायाम् अष्टाङ्गहृदयसंहितायां सूत्रस्थाने आयुष्कामियो नाम प्रथमोऽध्यायः। हरि ओम्। यथा सोमः प्रातःसवने अश्विनोर्भवति प्रियः एवामे अश्विनावर्च आत्मनि ध्रियताम् यथा मधुकृत संभरन्ति मधावधि एवामे अश्विनावर्च आत्मनि ध्रियताम् यथा मक्षा इदं मधु न्यञ्जन्ति मधावधि एवामे अश्विनावर्चस्तेजो बलमोजश्च ध्रियताम् अश्विना सार्गेण मामधुनान्तं शुभस्पति यथा वर्चस्वतीं वाच मावदानि जनागम अनु। हरि ओम्। हरि ओम्। गर्भं धेहि सिनीवाली गर्भं धेहि सरस्वती गर्भं ते अश्विनो ओ देवा वाधत्तां पुष्करश्रजा। हरि ओम्। So this was chanting of Ashvino Shukta, followed by Ashtanga Hridayam Sutrasthana chapter 1, and ending with verse from Rig Veda, as was taught at Ayurveda Academy, Bangalore. And if the question is coming that how I did it, that is by listening repeatedly to recording by Ram Manohar sir. There are many videos available on YouTube of Charak, Ashtang, so you can do that. Or for me personally, Ram Manohar sir's chanting was apt. So if you just repeatedly listen to it, it comes like a song to you, and that's what memory is. Sharistan chapter 1, towards the end, they have told about memory. So it's Punashrutat, one of the 8 methods. Repeatedly listening to it, and just like a song, it happens. Even for our studies, the more we revise, it comes to us. So
And any other further queries if you have, because I'm recently studying memory, both ancient and modern studies, so we can discuss. Best of luck.